वंशम प्रथम सर्ग पारायण। वागर्धाविव संपृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। क्व सूर्यप्रभवो वंश क्व चाल्पविषयामति तितिर्षुर्दुस्तरं मोहात् उडुपे नाश्मि सागरम्। मंदः कवीयशः प्रार्थी गमिष्यामुपहास्यताम् प्रांशुलभ्ये फले लोभादुतबाहुरिव वामन। अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मणौ वज्रसमुत्कीर्णे शूद्रस्यैवास्त्रिमे गतिः। सोऽहमाजन्म शुद्धानां आफलोदयकर्मणाम् आशमुद्रक्षितीशानाम् अनाकररथवर्त्मनाम्। यथा विधियुताग्नीनां यथा कामाचितार्थिनां यथा पराधदण्डानां यथा कालप्रबोधिनाम्। त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम्। शैशवे अभ्यस्तविद्यानां यौवने विषयेषिणां वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम्। रघूणामन्वयं वक्षे तनुवागविभवोऽपि सन् तद्गुणैकर्णमागत्य चापलाय प्रचोदितः। तत्तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्न संलक्ष्यते ह्यग्नौ विशुद्धिक्षामि कापि वा। वैवस्वतो मनुर्नाम माननीयो मनीषिणां मासीन्मैक्षितामाद्य प्रणवच्छन्दसामिव। तदन्वये शुद्धिमती प्रसूता शुद्धिमत्तर दिलीप इति राजेन्दु इन्दुक्षीरनिधाविव। व्यूढोरश्कुवृखस्कन्ध शालप्रांशुर्महाभुज आत्मकर्मक्षमं देहं शास्त्रो धर्म इवाश्रितम्। सर्वातिरिक्तसारेण सर्वतेजोभिभाविनां स्थितः सर्वोन्नतेर्नोर्विक्रान्त्वा मेरुरिवात्मनाम्। आकारसदृश प्रज्ञ प्रज्ञया सदृशागम आगमैर्सदृशारम्भ आरम्भ सदृशोदयः। भीमकान्तैर्नृपगुणैर्ष बभूवोपजीविनाम् आदृश्यस्वाभिगम्यश्च यादो रत्नैरिवार्णव। रेखामात्रमपि क्षुण्णात् आमनो वर्त्मनः परं न व्यतीयुः व्यतीयुः प्रजास्तस्य नीयन्तु नेमिवृत्तयः। प्रजानामेव भूत्यर्थं स ताभ्यो बलिमग्रहीत् सहस्रं गुणमुत्स्रष्टुम् आदत्ते हि रसं ब्रवीः। सेनापरिषदस्तस्य द्वयमेवार्थसाधनम् शास्त्रेष्वकुण्ठिता बुद्धिर्मोर्वी धनुषी चातता। तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेया प्रारम्भा संस्कारा प्राक्तना इव। जुगोपात्मानमत्रस्थो भेजे धर्मं मनातुरः अगृद्धनुराददेशोऽर्धम् आसक्तः सुखमान्वभूत्। ज्ञाने मौनक्षमासक्तौ त्यागे श्लाघा विपर्यय गुणागुणानुबन्धित्वा तस्य प्रसवा इव। अनाकृष्टस्य विषयैर्विद्यानां परदृश्वनः तस्य धर्मरतेराशीत् वृद्धत्वं जरसा विना। प्रजानामेव विनयाधानादाभरणाद्भरणादपि स पिता पितरस्तासां केवलं जन्म हेतव।
स्थित्यै दण्डयतो दण्ड्यान् परिणेतुः प्रसूतये अप्यर्थकामौ तस्यास्तां धर्म एव मनीषिणाम् दुदोहगामसयज्ञाय सस्याय मघवादिवम् सम्पद्भिनियमेनोभौ ददतुर्भुवनद्वयम् न किलानुययस्तस्य राजानो रक्षितुर्यसः व्यावृता यत्परस्वेभ्यः श्रुतौ तस्करता स्थिता द्वेष्योऽपि सम्मतः शिष्ट तस्यार्थस्य यथौषधम् त्याज्यो दुष्टप्रियोऽप्यासीतुङ्गुली उर्गक्षता तं वेधा विदधेनूनं महाभूतसमाधिना तथा हि सर्वे तस्याशन् परार्थैकफला गुणा स वेला प्रबलयां परीखीकृतसागराम् अनन्यशासनामुर्वीं शशासैकपुरीमिव तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजा पत्नी सुदक्षिणेत्यासीत् अध्वरस्यैव दक्षिणा कलत्रवन्तम् आत्मानम् अवरोधे महत्यपि तया मेने मनस्विन्या लक्षम्या च वसुधाधिप तस्यामात्मानुरूपायामात्मजन्मसमुत्सुकः विलम्बितफलैकालं स निनाय मनोरथैः सन्तानार्थाय विधये स्वभुजादवतारिता तेन दुर्जगतो गुर्वी सचिवेषु निचीक्षिपे अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम् बिभ्रद्गम्भीरनिर्घोषम् एकं चन्दनमास्थितौ प्रावृषण्यं पयोवाहं विद्युद्दैरावताविव मा भूदाश्रमपीडेति परिमेय पुरशरौ अनुभावविशेषा तु सेना परिवृताविव सेव्यमानौ सुखस्पर्शशालनिर्यासगन्धिभिः पुष्परेणुकिरैर्वातैराधूतवनराजिभिः मनोभिरामा शृण्वन्तौ रथनेमीश्वनोन्मुखैः षडत्संवादिनी केकाद्वित्रा भिन्ना शिखण्डिभिः परस्पराक्षिसादृश्यं मधुरोज्झितवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु श्रेणीबन्धात्वितन्वद्भिरस्तम्भां तोरणस्रजम् सारसैकलनिर्ह्रादैः क्वचिदुन्मितनाननौ पवनस्यानुकूलत्वात् प्रार्थनां सिद्धिसंसिनः रजोभिस्तुरगोत्कीर्णैरस्पृष्टालकवेष्टनौ सरसीश्वरविन्दानां वीचिविक्षोभशीतलम् आमोदमुपजिघ्रन्तौ स्वनिःश्वासानुतारिणम् ग्रामे स्वात्मविसृष्टेषु यूपचिह्नेषु यज्वनाम् अमोघा प्रतिगृह्णन्तौ अर्घ्यानुपपदमाशिषः हे अङ्गवीनमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम् प्राप्याभिख्यातयोरासीत् व्रजतो शुद्धवेशयो हिं निर्मुक्तयोर्योगे चित्राचन्द्रमसौरिव तत्तद्भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शन अपि लङ्घितमध्वानं बुबुधेनाबुधोपमः स दुष्प्राप यः
प्रापदाश्रमं श्रान्तवाहना सायं संयमिनस्तस्य महर्षेर्महिषी सखः वनान्तरादुपावृत्तैः समीकुशफलाहरैः पूर्यमाणम् अदृश्याग्निर्प्रत्युदातैस्तपस्विभिः आकीर्णं ऋषिपत्नीनामुटजद्वाररोधिभिः अपत्यैरिव निवार भागधेयोचितैर्मृगैः सेकान्ते मुनिकन्याभिः तत्क्षणोचितवृक्षकम् विश्वासाय विहङ्गानां मालवालाम्बुपायिनाम् आतपात्य संक्षिप्त निवारासु निवसादिभिः मृगैर्वर्तितरो मन्थं मुटजाङ्गनभूमिषु अभ्युत्थिताग्निर्पिशुनैः अतिथीनां श्रमोन्मुखान् पूनानं पवनोद्धूतैः धूमैराहुतिगन्धिभिः अथ यन्तारमादिश्य धुर्यान् विश्रामयेतिशः तामारोहयत्पत्नीं रथादवततार च तस्मै सभ्यासभार्याय गोप्त्रे गुप्तन्तमेन्द्रियाः अर्हणामर्हते चक्रुमुनयो नयचक्षुषे विधेसायन्तनस्यान्ते स ददर्श तपोनिधिम् अन्वाशितम् अरुन्धत्या स्वाहयेव हविर्भुजम् तयोर्जगृहतु पादान् राजा राज्ञी च मागधी तौ गुरुपत्नी च प्रीत्या प्रतिननन्दतु तमातिथ्यक्रिया शान्त रथक्षोभ परिश्रमम् प्रपृच्छ कुशलं राज्ये राजा राज्याश्रममुनिं मुनिः अथाथर्वनिधेस्तस्य विजितारी पुरः पुरः अर्थामर्थपतिर्वाचम् आददे वदतां वरः उपपन्नं ननु शिवं सप्तस्वङ्गेषु यस्य मे देवीनां मानुषीणां च प्रतिहर्ता त्वमापदाम् तव मन्त्रकृतो मन्त्रै दूरात् प्रशमितारिभिः प्रत्यादिश्यन्त इव मे दृष्टलक्ष्यभिदः सरा हविरावर्जितं होतस्त्वया विधिवदग्निषु वृष्टिर्भवति शस्यानाम् अवग्रहविशोषिणाम् पुरुषायुषजीविन्यो निरातङ्का निरीतय यन्मदीया प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम् त्वय्येवं चिन्त्यमानस्य गुरूणां ब्रह्मयोनिना सानुबन्धा कथं न स्युः सम्पदो मे निरापदः त्वद्भातवैतस्याम् अदृष्टसदृशप्रजम् न मामवती शब्द्वीपा रत्नसूरिरपि मेदिनी नूनं मत्तः परं वस्याः पिण्डविच्छेददर्शिना न प्रकामभुजस्रादेष्वधा सङ्ग्रहतत्पराः मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिःश्वासैः कवोष्णमुपभुज्यते सोऽहमिद्याविशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च लोकालोक इवाचल लोकान्तरसुखं पुण्यं तपोदानसमुद्भवं सन्ततिसुधवंस्या हि परत्रेह च शर्मणे
तया हीनं विधातर्मा कथं पश्यन्न दूयसे सिक्तं स्वमिव स्नेहात् बन्ध्यमाश्रमवृक्षकम् असह्यपीडं भगवन् अनृणं मन्त्यमवेहि मे अरुन्धुन्दन्निवालानं अनिर्वाणस्य दन्तिनः तत्तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकुणां दुरापेर्थे त्वदधीना सिद्धय इति विज्ञापितो राज्ञा ध्यानस्तिमितलोचनः क्षणमात्रं ऋषिस्तस्थौ सुप्तमीन इव हृदा सोऽपश्यत् प्रणिधानेन सन्ततिः स्तम्भकारणम् भावितात्मा भुवो भर्तुरथैनं प्रत्यबोधयत् पुरा सक्रमुपस्थाय तयोर्विप्रतियास्यतः आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिपथि धर्मलोभभयात्राज्ञी मृतुष्णातामिमा स्मरन् प्रदक्षिणाक्रियार्हायाम् तस्यां त्वं नादुषा नाचरः अवजानासि मां यस्मात् तदस्ते न भविष्यति मतप्रसूतिमनाराध्य प्रजेति त्वां सशापसा स शापो न त्वया राजन् न च सारथिना श्रुतः न दत्याकाशगङ्गाया स्रोतस्युद्यामदिग्गजे ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्य पूजाव्यतिक्रमः हविषे दीर्घशत्रस्य सा चेदानीं प्रचेतसः भुजङ्गपीहितद्वारं पातालम् अधितिष्ठति सुतां तदीयां सुरभे कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कामदुधाहिषा इति वादिन एवास्य होतुराहुतिसाधनम् अनिन्द्यानन्दिनी नाम धेनुरावृतवृतेवनात् ललाटोदयमाभूग्नं पल्लवस्निग्धपाटला बिभ्रति श्वेतरोमङ्कम् सन्देव शशिनं नवम् भुवं कोष्णेन कुण्डोऽग्नि मेध्येनावृतपृथादपि प्रस्रवेणाभिवर्सन्ति वत्सालोकप्रवर्तिना रजः कणैः स्पृशद्भिगात्रमन्तिका तीर्थोऽभिषेकजां शुद्धिम् आदधानामहीक्षितः तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञतपोनिधि याज्यमाशंसिता वन्ध्य प्रार्थनं पुनरब्रवीत् अदूरवर्तिनीं सिद्धिं राजन् विगणयात्मनः उपस्थितेयं कल्याणी नाम्नी कीर्तित एव यत् वन्यवृत्तिमिमां
सश्वद् आत्मानुगमनेन गाम् विद्यामभ्यस्यनेनैव प्रसादयितुम् अर्हसि। प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरे निषण्णायां निषीदास्यां पीताम्भसि पिबेरपः वधुर्भक्तिमती चैनाम् अर्चिता मातपोवनात् प्रयता भ्रातरन्वेतु सायं प्रत्युद्वरजेदपि इत्याप्रसादादस्यास्त्वं परिचर्यापरो भव अविघ्नमस्तु ते स्थेयाः पीतेव धुरिपुत्रिणाम् तथेति प्रतिजग्राह प्रीतिमान् सपरिग्रह आदेश देशकालज्ञः शिष्यः शासितुरानतः अथ प्रदोषे दोषज्ञः संवेशाय विशां पतिम् शोनो शोनृतवाक्स्रष्टुः विषसर्जोर्जितस्त्रिया सत्यामपि तपसिद्धौ नियमापेक्षया मुनिः कल्पयामाश वन्यामेवास्य संविधा निर्दिष्टां कुलपतिनां सपर्णशालां मध्यास्य प्रयतपरिग्रह द्वितीयः तच्छिष्याध्ययन निवेदितावशाना संविष्टः कुशशयने निशां निनाय इति रघुवंश महाकाव्य प्रथम सर्ग समाप्तम्। धन्यवाद। नमः संस्कृताय।